सौन्दर्यलहरी। भूमौ स्खलितपादानां भूमिरेवावलम्बनम् त्वयि जातापराधानान् त्वमेव शरणं शिवे। प्रथम भाग आनंद लहरी। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिचादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुन् तव चरणपङ्केरुहभवौ विरेचिस्तैचिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिक् कथमपि सहस्रेण शिरसां हरसंक्षुद्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्ता मणिगुणनिका जन्मजलधौ निमग्नानान्दं श्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासीत् प्रकटितवाराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वान्नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पैचविशिखाः वसन्तस्सामन्तो मलयमरुदायो धनरथः तथाप्येकस्सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामाकरिकलभकुम्भस्तननता परिक्षीणामध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमथितुराहो
सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवन वति चिन्तामणिगृहे शिवाकारे मयिचे परमशिवपर्यङ्कनिलयां भजन्ति त्वान्धन्या कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसि सुधाधारासारैश् चरणयुगलान्तर्विगलतैः प्रपञ्चं सेचन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पैचभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत् त्रिवलयत् त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरेचित् प्रवृतयः यदा लोकौत्सुक्या दमरललनायान्ति मनसा तपोभिर्दुष्प्रापा मपि गिरिशसायुज्य पदवीं नरवर्षीयां सन् नयनविरसन्नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धात् कुचकलशविस्त्रस्तसिचया हठात् त्रुट्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फणिकघटिकापुस्तककरां सकृन्नत्
नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः भणितयः कवीन्द्राणाय चेतक् कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरेचिप्रेयस्यास्तरुणतर शृङ्गारलहरी गवीराभिर्वाग्भिर्विदधति सतां रैजनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सक्कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामूर्वी मरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य वनहरिणशालीननयनास् सहोर्वश्यावश्यात् कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तददो हरार्धन्ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः नयति वनिता इत्यतिलघुत्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणान्दर्पं शमयति शकुन्ताधिपैव ज्वलप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्वीन् तपनशशिवैश्वानरमयीन् निषण्णां षण्णामप्युपरि कमलानान्तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं भवन्ति त्वन्दासे मयि वितरदृष्टिं सकरुणामिति स्तोतो वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम्
त्वयारुत्वा वाम वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो रपरमपि शङ्केरुतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभन्त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वस्तर्वन् तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शाश्वत मुकुलितकरोतं समकुटाः विरेचिः पैचत्वं व्रजति हरिराप्नोति विरतिं विनाशङ्कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्य क्रमणमशनाद्याहुतिविधिः प्रणामस्तवेशस् सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालयक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलन् तव जननि ताटङ्कमहिमा किरीटं वैरेचं परिहरपुरः कैटभविदः कठोरे कोटीरे स्खलसि जहिस्जम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वा महमिति सदा भावयन्तः
किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितिस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटनास् स्वतन्त्रं ते तन्त्रं क्षितितलवमार्तितरदिदम् शिवः शक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहं सशक्रस्तदनु च परामारहरयः अमीरुल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिर्लक्ष्मीं त्रितयमिदमादौ तव मनोर्निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमग्नघम् अतः शेषशेषीत् ययमुभयसाधारणतया स्थितस्सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसित् त्वमापस्त्वं भूमेस्त्वयि परिणतायान्न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भो वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोक्कान्त्या यान्त्याः शशिकिरणसारूप्यसरणे
विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्या परिणतिर्यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तये जननि महतीं तायै च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिः स्फुरणया स्फुरन्नानारत्ना भरणपरिणन्देन्द्रधनुषं तव श्यामं मेघं कमपि मणिपपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमद्धाताण्डवनटम् उभाभ्यामेताभ्यां मुदय विधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम्। द्वितीय भाग सौंदर्य लहरी। गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच् छुरणशबलै चन्द्रशकलं धनुषौनाशीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णै चिकुरनिकुरुम्बन् तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवासस्रोतस् सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमेरद् द्विषां वृन्दैर्वन्दी कृतमिव नवीनार्ककिरणम्
सहस्रश्रीभिरलकैः परीतन्ते वक्त्रन् परिहसति पङ्केरुहरुचिम् दरस्मिरेयस्मिन् दशनरुचिकीजल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहनचक्षुर्मधुलिहः ललाटल्लावण्यद् द्युतिविमलमाभाति तव यद् द्वितीयं तन्मन्ये मकुटघटितैश्चन्द्रशकलम् विपर्यासन्यासा दुभयमपि सम्भूय च मिथस् सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनित् त्वदीये नेत्राभ्यां मधुकररुचेभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्तु ते सव्यन् तव नयनमर्कात्मकतया त्रियामावामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यान् दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैक कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवन्तत् तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तव कमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुय्चन्तौ दृष्ट्वा तव नवरसास्वादतरला वैसूया संसर्गा दलिकनयनं केचिदरुणम् शिवे शृङ्गारार्द्रा तदितरजनेकुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मिराते मयि जननी दृष्टिस्सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्बेतुश्चित्त
प्रशमरस वेद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तवा कर्णाकृष्टस् स्मर शरविलासं कलयतः विभक्तत्रैवर्ण्यौ व्यतिकरितलीलाय जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनःस्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रन् तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनयेति ध्रुवममुन् त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदययाति जगति तवेत्याहुस्सन्तो धरणिधरराजन् यतनये त्वदुन्मेषाजातै जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिरुतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाश्शफरिकाः इयै च श्रीर्बद्धच् छदपुटकवाटङ्कुवलयै जहाति प्रत्यूषे निशिच विघटय्य प्रविशति दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्नपय कृपया मामपि शिवे अनेनायन्धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालन्ते पाली युगलमगराजन्यतनये न केषामाधत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् न पाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलै चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य गृह्यत् यवनिरथमर्क्य
केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्ति रमृतलहरी कौशलहरीः पिबन्त्या शर्वाणिः श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते असौ नासावंशस्तुहिनगिरिवंशध्वजपटित् त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहन्नन्तर्मुक्ताः शिशिरतरनिश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचिः प्रवक्ष्ये सादृश्यै जनयतु फलं विद्रुमलता न बिम्बन्तद्बिम्ब प्रतिफलनरागादरुणितन् तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालन् तव वदनचन्द्रस्य पिबताय चकोराणामासि दतिरसतया चैचुजडिमा अतस्ते शीतांशो रमृतलहरीमम्ल रुचयः पिबन्ति स्वच्छन्दन् निशि निशि वृषङ्कायिजिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रीडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायास् स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपरुतशिरस्त्रैः कवचिभिर्निवृत्तैश्चण्डांशत् त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपैच्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवान् निजावीणावाणी निचुलयति चोले
कराग्रेण स्पृष्टन् तुहिनगिरिणावत्सलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथंकारं ब्रूमस्तव चिबुकमौपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितुःकण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं स्वतश्वेताकाला गुरुबहुलजम्बालमलिना मृणालीलालित्या वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसंख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवान् त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीमृद्वीणान् तव भुजलतानाय चतसृणाय चतुर्भिस्सौन्दर्यं सरसिजभवस्तौतिवदनैः नखेभ्यस्तन्त्रस्यन् प्रमथमथनादन्धकरिपोष चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्द्योतैर्नवनलिनरागौ विहसितां कराणान्ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलै यदि क्रीडल्लक्ष्मी चरणतललाक्षारुणदलम् समन्दे विस्कन्दद् विपवदनपीतं स्तनयुगं तवेदन्नखेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्का कुलितहृदयो हासजनकस्वकुम्भौ हेरम्भः परिमृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमाणिक्यकुप्तुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्च च दलनौ वहत्यम्बस्तम्बे रमदनुजकुं
प्रभृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकां कुचा भोगो बिम्बा धररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्यादत्तन् द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानां मजनिकमनीयः कवयिता हरक्रोधज्वाला वलिभिरवलीडेन वपुषा गभीरे तेनाभि सरसीकृतसङ्गो मनसिजः समुत्तस्थौ तस्मा दचलतनये धूमलतिका जनस्ताय जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतन् तनुभूतं व्योमः प्रविशदिव नाभिं कुहरिणीम् स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालङ्कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धिर्गिरिशनयनाना विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तिर्नारीतिलकशनकैस्तृट् यत इव चिरन्ते मध्यस्यत् त्रुटिततटिनीतीरतरुणा समावस्थास्थिम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत् तटघटितकूर्पासविदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गा दलमिति वलग्रन्तनुभुवा त्रिधा नद्धन्देवित् त्रिवलिलवलीवल्लिभिरिव गुरुत्वविस्तारं क्षितिधरपतेः पार्वती निजान् नितम्बादाच्छिद्यत् त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णा
नितम्बप्राग्भारस्थगयति लघुत्वन्नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटली मुभाभ्यामुरुभ्यामुभयमपि निर्जेत्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रन् द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः श्रुतीनां मूर्धानो दधति तव यौशेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षालक्ष्मी ररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोस्तवास्मै द्वन्द्वाय स्फुटरुचिरसालाक्तकवते असूयत्यत्यन्तै यदविहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितल्ललाटे भर्तारै चरणकमले ताडयति ते चिरादन्तशल्यन् दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायान्निद्राणन् निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथन्नीतं सद्भिक् कठिनकमठीकर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तन्
दृषदि दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिस्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतान् दरिद्रेभ्यो भद्रां श्रियमनिष महनाय ददतौ ददाने दीनेभ्यः श्रियमनिषमाशानुसदृशी ममन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तव कसुभगे यातु चरणे निमज्जन्मज्जीवक करणचरणषट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसस्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमयि जीररणितच् छलादाचक्षाणै चरणकमलै चारुचरिते गतास्ते मयि च त्वन् द्रुहिणहरिरुद्रेश्वरभृतः शिवस्त्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशान्दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरलामन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे भृशन्तन्वीमध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बै जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निविडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोस्सपर्यामर्यादा तरलकरणानामसुलभा तथा ये ते नीताश् शतमखमुखा सिद्धिमतुलान् तव द्वारोपान्तस्थितिभिरणिस्माद्याभिरमराः कलत्रौ वैधा
भवति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गः कुरवक तरोरप्यसुलभः गिरामाहुर्देवीन् द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमाद्रितनयां तुरीयकापे त्वन् दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णीजनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरैर्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो पलजललवैरार्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणन् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्। अनुबन्धः समानीतः पद्भ्यां मणिमुकुरतामम्बरमणिर्भयादास्यादन्तस्तिमितकिरणश्रेणिमसृणः दधाति त्वद्वक्त्र प्रतिफलनमश्रान्तविकचन् निरातङ्कैचन्द्रान् निजहृदयपङ्केरुहमिव समुद्भूतस्थूलस्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पक् कतिचन कदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्म विमलाः भवत्या ये भक्ताः परिणति रमीषामि यमुमे निधे नित्यस्मेरे निरवधिगुणे नीतिनिपुणे निराघातज्ञाने नियमपरचित्ते
चित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतिपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमाम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्री गोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ सौन्दर्यलहरी सम्पूर्णा। ॐ